कवितार्किकेसरी वेदान्ताचार्यवर्गो मे निधत्तां सदा हृदि। द्विविदेश क्षेत्रादि वर्णन उपसंहारः यामुनतीर्थाश्रमिणौ रामानुजमुनिः मुकुन्दश्च आद्यं त्रिवेणुधरम् अधिकम् अन्यदं तामेकवेणुधरम्। अयं श्लोकः किं कथयति? अयम् अत्र अयं श्लोकः श्लेषात्मकः श्लोकः। रामानुजमुनिः नाम यामुनतीर्थ आश्रमिणौ। यामुनतीर्थं नाम यामुनाचार्य नामक गुरोः शिष्याः। एवम् आश्रमिणौ इत्युक्ते चतुर्थ तयोः किमस्ति? आद्यं रामानुजरूपं त्रिवेणुधरं। त्रिवेणुधम त्रिदण्डधारी अस्ति। सन्यास श्रेष्ठता किमस्ति? न एकवेणुधारकम् एकवेणुधरः। श्रूयते वा? हेलो स्वामी किमपि न श्रूयते। किमर्थं? नेट् प्राब्लम् इति मन्ये। नेट् प्राब्लम् इति मन्ये। अधुना श्रूयते स्वामी। ஹலோ மேடம் இப்ப கேக்குறதா? இப்ப கேக்குது. பட் நடுவுல கட் ஆயிடுறது. அது என்ன நெட் ப்ராப்ளமா என்னன்னு? अतः अत्र किं करोति? आद्य वेणुधरम् अधिकम् अन्यदा वेणुधरम् इत्यनेन आद्यम् आद्यः नाम सृष्टिकाले जगतः एते जगद्धर्कस्थिति लय कारणभूतः अयं मुकुन्दः इति श्लोकस्य तात्पर्यम्। अत्र महान् विशेषः इत्युक्ते रामानुजशिष्यः भगवतः कृष्णोः विषयः च वर्णितः। अनन्तरं कडाक्षलहरी मुहुः कवलितामृतस्थो मया विलोचनयुगश्रिया विवृत सर्वदानव्रतं सुखाधिभिरुपासितं शुभचरित्रभाजो जनाः समस्तभयवारणं शरणयन्ति नारायणं। स्वामी अयं श्लोकः किं कथयति इत्युक्ते कटाक्षलहरी लहरी नाम विशेषः। कटाक्षाणां लहरी मुहुः वारं वारं तादृश लहरी मुहुः कबलित अमृतस्तोमः अमृत इव अमृतनिधिरिव कटाक्षलहरी वर्तते। अनन्तरं किमस्ति? विलोचनश्रिया। विलोचनं नाम तादृश नेत्रयोः युगलतया प्रकटीकृतं विवृत सर्वदानव्रतं। सर्वदानः इत्युक्ते
भक्तानां सर्वेषां दानं यत् तादृशरूपेण विद्यमानं सुखादिभिरुपासितं न सनक सनंदन सनत कुमार सनत सुजात सुख ब्रह्मादि महर्षिभिः यदुपासितं समस्त भयवारणं सर्वेषामपि भयानां निवारकं नारायणं नारायणस्य यदि चरितं वर्तते शुभचरित्रवाजाः जनाः वर्णयन्ति सः भगवन्तं श्रीमन्नारायणं स्वरक्षकत्वेन मन्वानः जनाः तत्र तं शरणं कुर्वन्ति नारायण शुभचरित्रं शृण्वन्ति तदेव मुख्यमिति मन्यन्ते। अनेन श्लोकेन अयमेव अर्थः उक्तः नारायणः एव सर्वफलप्रदाता अतः तस्य कटाक्षलहरी विशेषेणेव सर्वं प्राप्तुं शक्यते इति उच्यते। अवगतं वा? आम् स्वामी। नाहं नापि च मत्सुतो न च सुराः सर्वेऽप्यमी तत्त्वता ध्यानादौ च सचेतसो मुनिगणाः जानन्ति विष्णोः पदम् इत्यन्नाभिसरोजशायि पृथुल स्वास्तारमाकर्णयन् चेते पन्नग सार्वभौमशयने श्रीपद्मनाभ श्रिया। स्वामी अयमपि श्लोकः उन्नतः। किम् इत्युक्ते तेजो युक्तः भगवान् दीप्तिमान् यन्नाभि सरोजं यस्मिन् नाभि कमले सायिनः शयनं तत् ब्रह्मा तावत् चतुर्मुख ब्रह्मा तावत् भगता उच्चारणं करोति। किं करोति इत्युक्ते विष्णुपदं न भगवान् विष्णुपदे न अहं विष्णु न मत्सुतः अहं भगवता विष्णुपदे नास्मि नाहं नापि मत्सुतः अथवा न मत्सुतः अपि नास्ति नाहं न मत्सुतो न च सुराः देवाः अपि न सन्ति किन्तु अमी सचेतसः मुनिगणाः सचेतसः मुनिगणाः इत्युक्ते सर्वे भगवन्तमेव सर्वदा स्तोत्रं कुर्वाणः सचेता मुनिगणाः जानन्ति विष्णोपदं भगवता विष्णोपदं ते एव जानन्ति नाहं जानामि वैकुण्ठम् इत्यादि तत्र भजन संप्रदाये अयं श्लोकः उच्यते खलु तद्वत् अहं तदा किं करोमि इत्यन्नाभिसरोजनायि पृथुल इति विष्णोः भगवतः पदं न जानामि तत् मम सुधा पुत्रोऽपि न जानाति शक्रादयः देवाः अपि न जानन्ति किन्तु ध्यानेनैव चित्तवृत्तिना एव यम नियम आसन प्राणायाम प्रत्याहार धारणा समाधिभिः सचेततः अंतःकरण मुनयः एव तत्त्वतो जानन्ति कं जानन्ति भौमसेने पन्नगः नाम आदिशेषः आदिशेष शयानं श्रियासी पद्मनाभं भगवन्तं तत्र जानन्ति का जानन्ति मुनयः जानन्ति कीदृशः मुनयः इत्युक्ते ध्यानादौ सचेतसः मुनिगणाः श्लोकार्थ अवगतो तमिழ்ல சொல்லட்டுமா என்ன சொல்றா அப்படிங்கிட்ட எனக்கு தெரியாது விஷ்ணுபதம் தெரியாது என்னுடைய குமாரன் தெரியாது தேவர்களுக்கு தெரியாது ஆனா நல்ல மனசோட இருக்கக்கூடியதான தியானத்தினாலே தத்துவத்தினாலே தெரிஞ்சவர்கள் முனிவர் தான் அதால இப்படி நாபி சரோஜ சாயான आकर्णयन् पद्मनाभः पन्नग सार्वभौमे अद आदिशेषे शयानः वर्तते भगवान् श्रीमन्नारायणः तत्र आदिशेषे शयानः वर्तते इति श्लोकः। अनन्तरम् एतत् भवन्तः जानन्ति उपवीतिनमूर्ध्वपुण्डवन्तं त्रिजगत्पुण्यबलं त्रिदण्डहस्तं शरणागतसात्तवाहमीडे श्रया शेखरिणं पतिं यतीनाम् अयं रामानुज विषयः श्लोकः उपवीतिनं यज्ञोपवीतधारयति रामानुज संप्रदाये सन्यासिनां यज्ञोपधारणं वर्तते
ऊर्ध्वपुण्ड्र तिलकम् ऊर्ध्वपुण्ड्रेण ऊर्ध्ववर्ति गोपीचन्दनादि तिलकयुक्ताः भवन्ति त्रिजगत् पुण्यबलं त्रयाणां लोकानां यत् पुण्यबलं तादृश मूर्तिमत् तत्र त्रिदण्डं किमर्थम् इत्युक्ते वाग्दण्डो अथ मनोदण्डः कायदण्डस्तथैव एते निहिता बुद्धो त्रिदण्डी स उच्यते त्रिदण्डी इति शब्दस्य अयमेव अर्थः एवं उपवीतिनम् ऊर्ध्वपुण्ड्रवन्दं त्रिजगत्पुण्यबलं त्रिदण्डगतं शरणागतसार्थवागमीडे एतावत् शरणागतिं कृतवन्तः तेषां सर्वेषामपि अभीष्टपूरकत्वात् सन्यासिनां पति रामानुजमीडे तादृश भगवन्तं पतिं यतीनां पतिं सन्यासिनां पतिः रामानुज यतीश्वर सरस्वती इति उच्यते खलु तादृश रामानुज सम्प्रदायस्य विद्यमान शिष्याणां सर्वेषां संरक्षकः अयम् आदिशेष अवतारभूतः रामानुजः इति श्लोकार्थः श्लोकार्थः अवगतो वा अवगतं स्वामी। अनन्तरं श्लोकः किमित्युक्ते कपर्दिमदकर्दमं कपिलकल्पनावाग्नाटकैः कुमारिलकुभाषितैः कुरुनिबन्धनग्रन्थिभिः तदागतगदासतैः तदनुसारि जल्पैरपि प्रतारितमिदं जगत् प्रगुणितम् यतीन्द्रोक्तिभिः स्वामी अयमपि श्लोकः इतिराजशब्दतो वर्तते कपर्दिमदकर्दमं कपर्दिमतम् इत्युक्ते कपर्दिमतं नाम शैवमतं शैवमतं यत् कलुषितं वर्तते कर्दमं नाम कलुषितं कपिलकल्पना नाटकैः कपिलमहर्षिणा यत् सांख्यशास्त्रे रूपं नाटकं कृतं तत् एवं कुमारिलघुभाषितैः कुमारिला इत्युक्ते मीमांसकः तेषां दुरुक्तयः कुमारिलघुभाषितैः गुरुनिबन्धनग्रन्थिभिः नाम तत्र गुरवः इति तत्र प्राभाकरमीमांसकाः तादृशरूपेण विद्यमान पुनर्जन्म मरणादिरूपं ये अङ्गीकुर्वन्ति तादृशरूपेण तदागतगता सति एवं रूपेण भगवः कथाः तत्र बौद्धैः जल्पितवादैः प्रदारिदमिदं जगत् प्रगुणितं यदीन्द्रोक्तिभिः परन्तु भगवता रामानुजाचार्येण एतत् सर्वं रामानुजस्य उपनिषद्भाष्य ग्रन्थरूपेण सर्वं अन्यमत अनुयायिभिः यदुक्तं तत्सर्वं दूरीकृतम् इति अस्य श्लोकस्य अर्थः श्लोकार्थः अवगतो वा ராமானுஜர் என்ன பண்ணார் கபர்தி மதம் சொல்லக்கூடியதான அந்த சைவ மதம் கபில முனிவருடைய சாங்கிய மதம் அப்படிங்கிற நாடகம் குமாரருடைய வார்த்தை எல்லாத்தையும் புத்தர்களுடைய கதாபாத்திரமான வாதங்கள் எல்லாத்தையும் ராமானுஜர் அப்படிங்கிற தன்னுடைய கருத்தங்கள் மூலமாக நிரசனம் பண்ணார் அப்படின்னு ஸ்லோகார்த்தம். அனந்தர ஸ்லோகः சம்பவே